श्रीं ददातु मे। क्षुत्पिपासामलाजैश्चामलक्ष्मीर्नाशयाम्यहम्। अभूतिमसमृद्धिं च सर्वार्निर्नुद मे गृहात्। गन्धद्वारां दुरादर्शां नित्यपुष्टां परीषिणीम् ईश्वरीगुं सर्वभूतानां तामिहोपह्वये श्रियम्। मनसः काममाकूतिं वाचः सत्यमसीमहि। पशूनागं रूपमन्नस्य मयश्री श्रियतां यशः। कद्दमेनः प्रजाभूता मयि सम्भव कद्धमा। श्रियं वासय मे कुले मातरं पद्ममालिनीम्। आपः सृजन्तु लक्ष्मीमीशानां सूर्याभां श्रियमेश्वरीं। चन्द्रसूर्याग्निसर्वाभां श्रीमहालक्ष्मीमुपास्महे। धनमग्निर्धनं वायु धनं सूर्यो धनं वसुः। धनमिन्द्रो बृहस्पतिर्वनुनं धनमश्नुते। वैनतेय सोमं पिबतु वृत्रः। सोमं धनस्य सोमिनो मह्यं ददातु सोमिनी। न क्रोधो न च मात्सर्यं न लोभो न सुभामतिः। भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपेत् सदा। वर्षन्तु देवि भावरिदिवो अभ्रस्य विश्रुतः। रोहन्तु सर्वबीजान्यवब्रह्मद्विषो जहि। पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदलायताक्षी। विश्वप्रिये विष्णुमनोनुकूले त्वत्पादपद्मं मयि सन्निधत्स्व। या सा पद्मासनस्था विपुलकटिखटी पद्मपद्मसङ्घा।